पञ्चाननाब्जभवषण्मुखवासवाद्याः त्रैविक्रमादिचरितं विबुधास्तुवन्ति भाषापतिं पठति वासरशुद्धिमारात् शेषाद्रिशेखरविभो तव सुप्रभातम्। ईषत्प्रफुल्लसरसीरुहनारिकेल पूगद्रुमादिषु मनोहरपालिकानाम् आवाति मन्दमनिलः सह दिव्यगन्धै शेषाद्रिशेखरविभो तव सुप्रभातम्। उन्नील्य नेत्रयुगमुत्तमपञ्जरस्ताः पात्रावशिष्टकदलीफलपायसानि भुक्त्वा सलीलमधकेलिशुकाः पठन्ति शेषाद्रिशेखरविभो तव सुप्रभातम्। तन्त्री प्रकर्षमधुरस्वनया विपञ्च्या गायित्यनन्तचरितं तव नारदोऽपि भाषा।